पुराणस्य कथं भवति हे प्रभो श्री विष्णुर्वाच प्रारब्धं पूज्यमानोऽपि गीताभ्यासरतः सदा समुक्तस्य सुखे लोके कर्मणानोपलिप्यते महापापादि पापानि गीताध्यानं करोति चेत् पर्यवर्षणं न कुर्वन्ते नरनीरलमम्बगा गीताया पुस्तकं यत्र पाठः प्रवर्तते तत्र सर्वाणि तीर्थानि प्रयागादीनि तत्र वै सर्वे देवाच ऋषयो योगिना पन्नगाचये गोपाला गोपिका वापि नारदोत्तमाश्रये सहायो जायते शीघ्रं यत्र गीता प्रवर्तते यत्र गीता विचारस्य पठनं पाठनं श्रुतं तत्राहं निश्चितं पृथ्वी निवसामि सदैव गीताश्रयेऽहं तिष्ठामि गीतामेतोत्तमं गृहं गीताज्ञानमुपसृत्य त्रीन् पालयाम्यहम् गीता मे परमादित्य ब्रह्मरूपाण संशयः अर्धमात्राक्षराणि सन्निर्वाच्यपदार्थिका चिदानन्देन कृष्णेन प्रोक्ता स्वमगतोऽर्जुनं वेदत्रये परानन्द तत्त्वार्थज्ञानमञ्जसा योऽष्टादश जपे नित्यं नरो निश्चलमानसः ज्ञानसिद्धिं स लभते ततो यति परं पदं पाठे समर्थ सम्पूर्णे तदर्थं पाठमाचरेत् तदा गोदानजं पुण्यं लभते नात्र संशयः त्रिभागं परमावस्तु गङ्गास्नानं फलं लभेत् षडं जपमानस्तु सोमयागं फलं लभेत् एकाध्यायं नित्यं पठते भक्तिसंयुतः रुद्रं लोकमवाप्नोति गणो भूत्वामसेक्षिरम् अध्याय श्लोकपादं वा नित्यं या पठते नरः स याति नरकां यावन्मानवतां वसुन्धरे गीताया श्लोकदशकं सप्तपञ्चमविषयं द्वैतीयेकं तदर्थं वा पठे नरः चन्द्रलोकमवाप्नोति वर्षामयितं ध्रुवम् गीतापाठसमायुक्तो वृतो मानुषतां भजेत् गीताभ्यासं पुनः कृत्वा लभते मुक्तिमुत्तमां गीतेच्युतरा संयुक्तो म्रियमाणो गतिं लभेत् गीतार्थश्रवणासक्तो महापापयुतोऽपि वा वैकुण्ठं समवाप्नोति विष्णुवासः मोदते गीतार्थं ध्यायते नित्यं कृत्वा कर्माणि भूरिशः जीवन्मुक्तः स विज्ञेयो देहान्ते परमं पदं गीतमाश्रित्य भावो भूभुजो जनकादयः निर्धूतकल्मषालोके गीतायाता परं पदं गीताया पठनं कृत्वा माध्यं नैव य पठेत् वृथा पाठो भवेत् तस्य श्रम एव हुताहुतः एतात्मना संयुक्तं गीताभ्यासं करोति यः सत्त्वामवाप्नोति दुर्लभां गतिमाप्नुयात् सूतोवाच महात्मने मे गीताय मया प्रोक्तं सनातनं गीतान्ते च पठेद्यस्तु यदुक्तं तत्फलं लभेत् ॐ पुराणे गीता महात्म्यं सम्पूर्णम्। जय श्री